हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 12. दिनं 32तमः श्लोकः। न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च, किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा। अत्र पदच्छेदः। न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च, किं नः राज्येन गोविन्द किं भोगैः जीवितेन वा। अत्र विजयं कृष्ण इत्यत्र अनुस्वारसन्धिः, राज्यं सुखानि इत्यत्र पुनः अनुस्वारसन्धिः, किं नः इत्यत्र अनुस्वारसन्धिः, पुनः नः राज्येन नो राज्येन इत्यत्र विसर्गस्य उत्वं भवति, पुनः ओकारादेशः, अतः गुणसन्धिः भवति, अतः नो राज्येन। अनन्तरं किं भोगैः अनुस्वारसन्धिः, भोगैर्जीवितेन तत्रापि विसर्गस्य रेफादेशः। अत्र सरलम् एव वर्तते वाक्यम् एतद्। अत्र अन्वयं पश्यामश्चेत् तत्र हे कृष्ण, अत्र वस्तुतः वाक्यद्वयम् अस्ति। अत्र हे कृष्ण काङ्क्षे न काङ्क्षे इति क्रियापदम्। अत्र काङ्क्षे इत्यस्य कर्तृपदमस्ति अहं, तत्र तत्पदम् अध्यार्तव्यं भवति। अहं न काङ्क्षे, अहं किं न काङ्क्षे इति चेत् तत्र विजयं राज्यं सुखानि च न काङ्क्षे। अहं विजयं राज्यं सुखानि च न काङ्क्षे। पुनः हे गोविन्द, अत्र अस्ति इति क्रियापदं वस्तुतः, किम् इति कर्तृपदम्। अत्र नः किम् अस्ति, अत्र नः इत्येतत् अस्माकम् अथवा अस्मभ्यम्, अस्माकं किम् अस्ति इति अर्थः। अत्र पुनः राज्येन नः किम् अस्ति, भोगैः नः किम् अस्ति, जीवितेन नः किम् अस्ति, एवं तत्र अन्वयः भवितुम् अर्हति। राज्येन भोगैः जीवितेन वा नः किम् अस्ति। अत्र अर्थः सरलतया अवगम्यते इति मन्ये। अत्र हे कृष्ण अत्र सम्बोधनारूपम्। अहं न काङ्क्षे, अहं न वाञ्छामि, अहं न इच्छामि, किं न इच्छामि, विजयं न इच्छामि, राज्यं न इच्छामि, सुखमपि न इच्छामि। इत्युक्ते एतत् सर्वम् अहं त्यक्तुं सिद्धः अस्मि, अथवा एतत् सर्वम् अहं त्यक्तवान्, अहम् एतत् सर्वं न इच्छामि। अनन्तरं हे गोविन्द, अत्र राज्येन अस्माकं किं भवति, अथवा भोगैः अस्माकं किं भवति, जीवितेन वा अस्माकं किं भवति। एतत् सर्वम् अहं न इच्छामि, एतेन किं प्रयोजनमस्ति इति सः अत्र पृच्छति। एतत् किमर्थम् अत्र एषः वदति चेत् तत्र निमित्तानि च पश्यामि विपरीतानि केशव, न च श्रेयो अनुपश्यामि हत्वा स्वजनमाहवे इत्यत्र श्रेय इत्यस्य पूर्वम् अस्माभिः दृष्टम्। तत्र पुरुषार्थमपि वयं न प्राप्नुमः इति उक्तं। तत्र पुरुषार्थे तत्र अर्थः अपि भवति, कामः अपि भवति। तत्र अर्थः भवति खलु जयप्राप्तौ इति चेत् तत्र उत्तरत्वेन एतत् श्लोकः भवति। अत्र अर्थः कामः तु भवति एव युद्धात् परं यदि जयः भवति चेत्, तथा नास्ति। अहं जयमपि न इच्छामि, राज्यमपि न इच्छामि, सुखमपि न इच्छामि, तर्हि किमर्थम् एतत् करणीयम् इति तत्र अस्य श्लोकस्य अवतरणं भवति प्रथमम्। द्वितीयम् एकं चिन्तनीयम् अत्र, एतद् अर्जुनः किमर्थम् एतद् वदति इति पृच्छामश्चेत्, धर्मस्य वैरुद्ध्यं सः तत्र पश्यति, अतः तत्र धर्म रक्षणार्थम् एतत् सर्वं त्यक्तुमपि सः सिद्धः अभवत् इत्यपि उच्यते। अत्र कस्य धर्मस्य रक्षणम् अत्र इति पृच्छामश्चेत्, अत्र वस्तुतः धर्मः द्विधः भवति। अत्र सामान्यः धर्मः पुनः विशेषधर्मः इति द्विधः भवति धर्मः। अत्र सामान्यः धर्मः नाम
सत्यं वद अथवा अस्तेयम् एतत् सर्वं सामान्यः धर्मः। अत्र सर्वैः आचरणीयः धर्मः। अत्र विशेषधर्मः इति कश्चन भवति। विशेषधर्मः नाम सः धर्मः कालदेशप्रसङ्गानुगुणं सः धर्मः आचरणीयः भवति। क्षत्रियकुलधर्मः कश्चन भवति। सः धर्मः सामान्यधर्मात् क्वचित् भिद्यते। कथम् इति पश्यामः चेत् सामान्यधर्मे उच्यते हिंसा न करणीया इति अयं तु सामान्यधर्मः। अत्र क्षत्रियधर्मः कः भवति? क्षत्रियधर्मे तु जनरक्षणार्थम् अथवा देशरक्षणार्थं हिंसा करणीया अथवा हिंसाकार्या वधः करणीयः इति उच्यते तत्र। अतः अत्र विशेषधर्मः क्षत्रियधर्मः भवति। सामान्यधर्मः हिंसा न कार्या इति सामान्यधर्मः भवति। अत्र वस्तुतः यत्र यत्र अनयोः धर्मयोः विपरीतता दृश्यते तत्र सर्वत्र विशेषधर्मस्यैव आचरणं करणीयम् इति धर्मशास्त्रम्। अतः अत्र वस्तुतः विशेषधर्मः कः अस्ति? हिंसा करणीया, युद्धं करणीयम् इत्येव अत्र विशेषधर्मः। परन्तु अत्र अर्जुनस्य मोहः अस्ति इति कारणेन एतत् सर्वं सः न चिन्तयति। सः अत्र सामान्यधर्मम् अवतारयति। अत्र सामान्यधर्मेण हिंसा न करणीया इति उच्यते। तेन हिंसा न करणीया, अहम् एतत् सर्वमपि अहं त्यक्तुमहं सिद्धः अस्मि अथवा अहं त्यक्तवान्, अहं न इच्छामि इत्येव सः वदति अस्मिन् श्लोके। सायम् एकः विषयः। तथैव अस्मिन् श्लोके अपरः अपि एकः विषयः वर्तते। वेदान्तशास्त्र पठनार्थम् अथवा वेदान्तशास्त्र ज्ञानार्थं तत्र अर्हता का अस्ति इति चेत् तत्र केचन विषयाः भवन्ति। तत्र वैराग्यं, मुमुक्षुत्वम् एवं तत्र वयं प्रायशः अग्रे वयं द्वितीय अध्यायस्य आरम्भे वयं पठिष्यामः। तथा यदि केचन अंशाः अथवा कानिचन लक्षणानि छात्रस्य भवति, स एव छात्रः वेदान्तशास्त्रम् अध्येतुम् अर्हति। तथा तेषु लक्षणेषु एकं लक्षणं तु वैराग्यं भवति। अत्र अस्मिन् श्लोके अयं श्लोकः तत्र अर्जुनस्य वैराग्यं दर्शयति। वैराग्यम् इत्येतत्तु वेदान्तशास्त्र अध्ययनस्य प्रथमं सोपानं भवति। अत्र अयं श्लोकः अथवा अस्मिन् श्लोके अर्जुनस्य वैराग्यम् अस्ति अथवा वैराग्यं दर्श्यते इति कारणेन तत्र अर्जुनः आत्मज्ञानशास्त्रस्य छात्रः भवितुम् अर्हति इति अत्र दर्श्यते। अत्र नाकाङ्क्षे विजयं कृशातो सः न इच्छति एतत् सर्वम्, अत्र वैराग्यं जायते इत्येव तत्र। अतः द्विधा तत्र दृश्यते। एकं तु मोहेन तस्य बुद्धिः विपरीतं चिन्तयति, अतः सामान्यधर्मः एव श्रेयान् इति मत्वा सः एतत् सर्वं त्यक्तुं सिद्धः भवति इति एकम्। अपरत्र तु अस्मिन् श्लोके तस्य वैराग्यं जायते, अतः अग्रे द्वितीयाध्याये तस्य आत्मज्ञानप्राप्त्यर्थं सः सिद्धताम् अर्हति इति अत्र द्वितीयः विषयः। एवम् अत्र विषयद्वयम् अस्ति अस्मिन् श्लोके। Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.